नमो नमः आदन्दानेभ्यः प्रतिदधानेभ्यः नमो नमः आयेभ्यः नमो नमः सज्जाविभ्यः नमो नमः आसेने भ्यः नमो नमः समज्योताभ्यः नमो नमः कृष्णज्योताभ्यः नमो नमः समाभ्यः समावरेभ्यः नमो नमः स्वेभ्यः सबलेभ्यः नमो नमः नमः व्यासनेभ्यः नमो नमः नमो नमः ग्रन्थेभ्यः ग्रन्थपदेभ्यः नमो नमः भातेभ्यः भातपदेभ्यः नमो नमः गणेभ्यः गणपतिभ्यः नमो नमः विरूपेभ्यः विश्वरूपेभ्यः नमो नमः महद्भ्यः सुल्लकेभ्यः नमो नमः रतेभ्यः रतेभ्यः नमो नमः सेनाभ्यः सेनाभ्यः नमो नमः चन्द्रभ्यः नमो नमः नक्षत्रकारेभ्यः नमो नमः